वो नमो नमः आसीनेभ्यश्चयानेभ्यश्च वो नमो नमः सपद्भ्यो व्याघ्रभ्यश्च वो नमो नमस्तिष्ठद्भ्यो यावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः महाव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगराभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो राधेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः सुलभेभ्यश्च वो नमो नमो ऋतेभ्यो ऋतेभ्यश्च वो नमो नमो ऋतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमः क्षत्रुदकारेभ्यश्च वो नमो नमः कुरारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यश्चेभ्यः निषादेभ्यश्च वो नमो नमः ईशकृभ्यः सर्वकृभ्यश्च वो नमो नमो हृदयभ्यश्च वो नमो नमः श्रुभ्यश्च वो नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च धन्वने च नमो गिरिशाय च दिव्यवेष्टाय च नमो नीरुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च क्षीप्याय च ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगर्याय च बुद्ध्याय नमः सोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरताय च नमः शूराय च विन्दने च नमो वर्मिणे च वरुतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय